म् अधश्रीयोपां पुष्पम् ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावा अपां पुष्पम् पुष्पवान् प्रजावान्पशुमान् भवति य एवं वेद यो पमायतनं वेद आयतनवान्भवति अग्निर्वा अपमायतनम् आयतनवान्भवति यो अग्नेरायतनं वेद आयतनवान्भवति आपो वा अग्नेरायतनम् आयतनवान्भवति य एवं वेद यो पमायतनं वेद आयतनवान्भवति वायुर्वा आयतनवान् आयतनवान्भवति यो वायोरायतनं वेद आयतनवान् आयतनवान्भवति आपो वैवायोरायतनम् आयतनवा॒न्भवति य एवं वेद यो पमायतनं आयतनवान् भवते असौ वैतपन्नपमायतनम् आयतनवान्भवति यो मुष्यतपत आयतनं वेद आयतनवान्भवति आपोवा अमुष्यत पत आयतनम् आयतनवान् आयतनवान्भवति य एवं वेद योपामायतनं वेद आयतनवान्भवति चन्द्रमा वा आयतनवान् भवते यश्चन्द्रमस आयतनं वेद आयतनवान्भवति आपो वै चन्द्रमस आयतनम् आयतनवान्भवति य एवं वेद योपामायतनं पमायतनं आयतनवान् आयतनवान्भवति यो नक्षत्रानिवा अपमायतनम् आयतनवान् आयतनवान्भवति यो नक्षत्राणामायतनं वेद आयतनवान् आयतनवान्भवति आपो वै नक्षत्राणामायतनं आयतनवान्भवति य एवं वेद यो पमायतनं वेद आयतनवान् आयतनवान्भवति पर्जन्यो वा अपामायतनम् आयतनवान् आयतनवान्भवते यः पर्जन्यस्यायतनं वेद आयतनवान्भवति आपो वै पर्जन्यस्यायतनम् आयतनवान्भवते य एवं वेद योऽपामायतनं वेद आयतनवान्भवते संवत्सरो वा॒ अपमायतनम् आयतनवान्भवति यः संवत्सरस्यायतनं वेद वै आयतनवान्भवति य एवं वेद यो ओप्सु नावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति ॐ शान्ति शान्तिशान्तिः ॐ